रामकृष्ण हरी श्रीमद गीतेतील तिसरा अध्याय कर्मयोग या अध्यायाचं वाचन आजच्या व्हिडिओमध्ये आपण करणार आहोत ओम श्री परमात्मने श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः अर्जुन उवाच जायसि कर्मनस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि वमे तदेकम वद निश्चित्य एन श्रेयः मप्नुयाम् श्री भगवानुवाच लोकेष्मिन् द्विधा निष्टा पुरा प्रोक्ता मयानघ कर्मयोगेन योगिनां न कर्मणा मनारम्भान् निष्कर्म्यं पुरुषो श्नते न च सन्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित क्षणमपि जातु तिष्ठत्य कर्मकृत कार्यते हवश कर्म सर्वप्रकृतिजैरगुणैः कर्मीन्द्रियाणि संयम्य यास्ते मनसा स्मरन् विमूढ़ात्मा मिथ्याचार उच्यते यस्वींद्रििया मनसा नियम्यारभतेर्जुन कर्मेद्रिियकमसक्त स विशिष्य नियत कुरु कर्म या कर्मण शरीरयात्रा चे न प्रसिद्धेद कर्मण यज्ञार्थात कर्मणो न्यत्र लोको यम कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्त संग समाचरः प्रजा श्रुष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविशध्वं मेषोऽस्तुष्ट देवान् भावयतानेन ते देवा भावयन्तुहा परस्परं भावयन्तस् श्रेय परमवाप्स्यथ इष्टान् भोगान् यो देवा दास्यन्ते यज्ञ भाविताः तैर्दत्तान् यो भुङ्क्ते स्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्विषैः भुंजते ते थव पाप ये भूतानि अन्नाभवता पर्जनयादन्न संभव परजन्यो पर्जन्यो यज्ञ कर्म सुद्भव कर्म ब्रह्मोद्भव विदि ब्रह्माक्षरसमुद्भव तस्मागत ब्रह्म ब्रह्माक्षर ब्रह्मा, निज्ञे प्रति एवं प्रवर्तितं चक्रं नानुवर्तयति ह यः अघायुरीन्द्रिया रामो मोघं पार्थ स जीवति यस्त्वात्मतिरेव स्यादात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यवपाश्रयः तस्मादसक्त सततम् कार्यं कर्म समाचर असक्तो ह्याचरन कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धि मास्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यं कर्तुमरहसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो तरोजन स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते नमे मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तम वाप्तव्यं वर्तयेव च कर्मणि यदि हेहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदे युरि मे लोका न कुरियाम कर्म चेदहु शंकरस्य च करतास्या उपहन्या मिमा प्रजाः सत्ता कर्मन्ने विद्वान् यथा कुर्वन्ति भारत कुर्याद्विद्वान् तथा सक्तश्च कीर्शूर लोकसंग्रहं न बुद्धिभेदं जनयेदज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि युक्त सचर प्रकृति क्रीय गुण कर्माश अहंकार विमूात्मा कर्ताहमीति मनते तत्व महाबाहो गुणकर्मिभागो गुणागुण वर्तन मज्जते प्रकृतिर्गुन समूढ़ सज्जंते गुणकर्मसु तान् विदो मन्दान् कृत्स्न विन्न विचालयेत् मयि सर्वाणि कर्माणि सन्यस्याध्यात्मचैतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न मुच्यन्ते तेऽपि कर्मभिः एतवेतदभ्यसूयंतो नानुतिष्ठन्ति मेमतम सर्वज्ञानविमूढां स्थान विद्धिनस्थान चेतसह सदृशं चेष्टते स्वस्या प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहकिं करिष्यते इंद्रियस्य इंद्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोरणवशमा अगच्छे तौहस्य तो परिपन्थिनो श्रेयान्स्वधर्मो विगुन परधर्मात्वुष्ठिता स्वधर्में निधन श्रेय पर धर्मो भयावह अर्जुन उवाच अथ कें प्रयुक् पापम चरतिपूरुषा अर्ष्णेय बलादीविता श्रीभगवाच कामेश क्रोधेश रजोगुन सभव महाशनो महापाप्मा विधेन मीह वैरी धूमेनावृयते वहथादर्शो मल नथोलबेनावृत गर्भस्तने आवृत ज्ञानमेतन ज्ञानो निवैना कामेन कौंतेय च इंद्रियानि मनो इंद्रियानि इंद्रिया मनोबुद्धिषा मुच्यतेतर्वोहय तस्मांद्रिया नियम्य भरतर्षभ पाप्मा प्रजहिन ज्ञान विज्ञाननाशनमिया पराण्याहुरीद्रियभ्यपरम मन मनसस्त बुद्धि परतस्तु सहा एवं बुद्धि परं बुद्ध्वा संस्थ भ्यात्मानं आत्मना जहे शत्रुं महाबाहो कामरूपं दुरासदं हरि ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषद सु ब्रह्मविद्यायाम् योगशास्त्रे श्री कृष्णार्जुन संवादे कर्मगोनाम तृतीय श्रीकृष्णारपणमस्तु श्रीगुरुचरणारविंदारपणमस्तु पुंडलि कारदार हरिव्ठल श्री ज्ञानदेव पंढरीनाथ भगवान की जय ज्ञानेश्वर महाराज की जय तुकाराम महाराज की जय सुबसन्तन की जय